श्रीमद् वाल्मीकि रामायणम् अयोध्याकाण्डम् त्रयस्त्रिंशः सर्गः। ब्राह्मणाय धनादि वितीर्य सीतालक्ष्मण सहितो रामो दशरथं द्रष्टुं तद्गृहं रजन्पति शोकाकुलमानसानां पौराणां बहुविध सम्भाषणं श्रुत्वा प्यवीकृतमना दशरथगृहं प्राप्य स्वागमनं बोधयितुं सुमन्त्रं चोदयामास। दत्वा तु सह वैदेह्या ब्राह्मणेभ्यो धनं बहु जग्मतुः पितरं द्रष्टुं सीतया सह राघवौ। ततो गृहीते प्रेष्याभ्याम शोभेतां तदायुधे मालादामभिरासक्ते सीतया समलङ्कृते। ततः प्रासादः प्रासादहम्यानि विमानशिखराणि च अभिरुह्य जनश्रीमानुदासीनो व्यलोकय नहि रत्यासु शक्यन्ते गन्तुं बहुजनाकुलाः। आरुह्य तस्मात् प्रासादादीनाः पश्यन्ति राघवं पदाति सानुजं दृष्ट्वा ससीतं च जनास्तदा। ऊचुर्बहुजना वाच शोकोपहत चेतसः यं यान्तमनुयाति स्म चतुरङ्गबलं महत् तमेकं सीतया साधम् अनुयाति स्म लक्ष्मणः। ऐश्वर्यस्य रसज्ञः सङ्कामानां चाकरो महान् नेच्छद्येवावृतं कर्तुं वचनं धर्मगौरवात् यान शक्या पुरा द्रष्टुं भूतैराकाशगैरपि तामद्य सीतां पश्यन्ति राजमार्गगता जनाः। अङ्गरागोचितां सीतां रक्तचन्दनसेविनीं वश्यमुष्णं च शीतं च नेष्यत् प्याशु विवर्णताम्। अद्य नूनं दशरथ सत्त्वमाविश्य भाषते नहि राजा प्रियं पुत्रं विवासयितुमर्हति। निर्गुणस्यापि पुत्रस्य कथं स्याद्विनिवासनं किं पुनर्यस्य लोकोऽयं जितो वृत्तेन केवलम्। अनृशं यमनुक्रोशश्रुतं शीलं न दमशमः राघवं शोभयन्त्येते षड्गुणाः पुरुषशभं राघवं शोभयन्त्येते षड्गुणाः पुरुषशभं। तस्मात् तस्योपघातेन प्रजा परमपीडिताः। औदकानीव सत्त्वानि ग्रीष्मे सलिलसङ्क्षयात् पीडया पीडितं सर्वं जगदस्य जगत्पतेः। मूलस्येवोघपातेन वृक्षः पुष्पफलोपगः। मूलं ह्येष मनुष्याणां धमसारो महाद्युतिः। पुष्पं फलं च पत्रं च शाकाश्चास्ते तरे जनाः। ते लक्ष्मण इव क्षिप्रं सपतयः सह बान्धवाः। गच्छन्तमनुगच्छामो येन गच्छति राघवः। उद्यानानि परित्यज्य क्षेत्राणि च गृहाणि च एकदुःखसुखारामम् अनुगच्छाम धार्मिकम्। समुद्धृत निधानानि परिध्वस्ताजिराणि च उपात्त धनधान्यानि हृतसाराणि सर्वशः। रजसाभ्यकीर्णानि परित्यक्तानि दैवतैः। मूषकैः परिधावद्भिर् उद्दिलैरावृतानि च। अपेतोदक धूमानि हीनसम्मार्जनानि च प्रणष्टबलिकर्मेज्यां मन्त्रहोमजपानि च।
दुष्काले नैव भग्नानि भिन्नभाजन भन्ति च अस्मत्यक्तानि कैकेयी वेश्मानि प्रतिपद्यतां वनं नगरमेवास्तु येन गच्छति राघवः अस्माभिश्च परित्यक्तम् पुरं सम्पद्यतां वनं बिलानि दंष्ट्रिणः सर्वे सानूनि मृगपक्षिणः त्यजन्वस्मद्भ्यात् भीता गजाः सिंहावनान्यपि अस्मत्यक्तं प्रपद्यन्तु सेव्यमानं त्यजन्तु च तृणमासफलादानं देशं व्यालमृगाद्विजम् मृगद्विजं प्रपद्यतां हि कैकेयी सपुत्रा सह बान्धवैः राघवेन वयं सर्वे वने वत्स्याम निर्वृताः राघवेण वयं सर्वे वने वत्स्याम निर्वृताः इत्येवं विविधा वाचो नानाजनसमीरिताः शुश्राव राघव श्रुत्वा न विचक्रेस्य मानसं सतु वेश्म पुनर्मातुः कैलास शिखर प्रभम् अभिचक्राम धर्मात्मा मत्तमादंग विक्रमः विनीत वीर पुरुषं प्रविश्यतु नृपालयं ददर्शाकस्थितं दीनं सुमन्त्रमविद्वरतः प्रतीक्षमानो बिजनं तदार्थम् अनार्थरूप प्रहसन् निवाथ जगाम रामः पितरं दिदृक्षुः पितुर्निदेशं विधिवत् शिकीषुः तत्पूर्वमैक्ष्वाक सुतो महात्मा रामो गमिष्यन् नृपमार्तरूपं व्यतिष्ठत प्रेक्ष्य तदा सुमन्त्रं पितुर्महात्मा प्रतिहारणार्थम् पितुर्निर्देशेन तु धर्ममत्सलो वनप्रवेशे कृतबुद्धिनिश्चयः स राघवः प्रेक्ष्य सुमन्त्रमब्रवीन् निवेदयन् स्वागमनं नृपाय मे इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अयोध्याकाण्डे त्रयस्त्रिंशः सर्गः।